ॐ श्री गणेशाय नमः। अथ श्री सूर्यमण्डलस्तोत्रम्। नमः सवित्रे जगदेकचक्षुषे जगतप्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चिनारायण शङ्करात्मने नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुःसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो रात्मा परमधाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं
यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीसूर्यस्तवराजस्तोत्र विनियोगः। ओम श्री सूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः अनुष्टुप् छन्दः। श्री सूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ओम रथस्थं चिन्तयेद् भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पदमादिभिः अलङ्कृतम्। ओं विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्ति हस्तो ब्रधनश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येषः स्तव इष्टः सदा मम श्री आरोग्यकरः चैव धनवृद्धे यशस्करः स्तव राजा इति ख्यातः त्रिषु लोकेषु विस्तृतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः भूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान्। नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरंचि नारायण शंकरात्मने। नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं
त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमति प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुसां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णो प्रात्मा परमधाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीसूर्यस्तवराजस्तोत्र विनियोगः। ओम श्री सूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः अनुष्टुप् छन्दः। श्री सूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ओम रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पदमादिभिः अलङ्कृतम्। ओं विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रधनश्च सर्वदेव नमस्कृतः
एकविंशतिः इत्येष स्तव इष्टः सदा मम। श्री आरोग्यकरः चैव धनवृद्धे यशस्करः स्तव राजा इति ख्यातः त्रिषु लोकेषु विस्तृतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत् सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयम् तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः भूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान्। नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरंचि नारायण शंकरात्मने। नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमति प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुःसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं।
यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वगतस्य विष्णो रात्मा परमधाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डल सुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते श्रीसूर्यस्तवराजस्तोत्र विनियोगः ओम श्री सूर्यस्तवराजस्तोत्रस्य श्री वसिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपापक्षय पूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः ओम रथस्थं चिन्तयेद् भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पदमादिभिः अलङ्कृतम् ओं विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रधनश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येषः स्तव इष्टः सदा मम श्री आरोग्यकरः चैव धनवृद्धे यशस्करः स्तव राजा इति ख्यातः त्रिषु लोकेषु विस्तृतः यः एतेन महाबाहो द्वे सन्ध्येस्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत् सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः भूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान् नमः सवित्रे जगदेकचक्षुषे
जगत प्रसूति स्थितिनाश हेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरंचि नारायण शंकरात्मने नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वित संभवात्मने सहस्रयोगोद भवभावभागिने सहस्रसंख्या युगधारिणे नमः यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं गूढमति प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुषामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विश्वसृजं प्रसिद्धं मुत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वगतस्य विष्णो रात्मा परमधाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां
तत्सवितुर्वरेण्यं सूर्यमंडल सुस्तोत्रं यह पठेत् सततं नरः सर्व पाप विशुद्धात्मा सूर्यलोके महीयते। श्री सूर्यस्तवराजस्तोत्र विनियोगः। ओम श्री सूर्यस्तवराजस्तोत्रस्य श्री वसिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्व पापक्षय पूर्वक सर्व रोगोपशमनार्थे पाठे विनियोगः। ओम रथस्थं चिन्तयेद् भानुं द्विभुजं रक्तवाससे दाडिमी पुष्प संकाशं पदमादिभिः अलंकृतम्। ओं विकर्तनो विवस्वांश्च मार्तंडो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्ति हस्तो ब्रधनश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येषः स्तव इष्टः सदा मम श्री आरोग्यकरः चैव धनवृद्धे यशस्करः स्तव राजा इति ख्यातः त्रिषु लोकेषु विस्तृतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत् सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः भूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान्। नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरंचि नारायण शंकरात्मने। नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मय दिव्यरूपं
पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमति प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णो रात्मा परमधाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीसूर्यस्तवराजस्तोत्र विनियोगः। ओम श्री सूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः अनुष्टुप् छन्दः। श्री सूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ओम रथस्थं चिन्तयेद् भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पदमादिभिः अलङ्कृतम्। ओं विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रधनश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येषः स्तव इष्टः सदा मम श्री आरोग्यकरः चैव धनवृद्धे यशस्करः
स्तव राजा इति ख्यातः त्रिषु लोकेषु विस्तृतः। यः एतेन महाबाहो द्वे सन्धेस्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत् सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः भूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान्। नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरंचि नारायण शंकरात्मने। नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमति प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुःसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्प
क्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वगतस्य विष्णो रात्मा परमधाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डल सुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीसूर्यस्तवराजस्तोत्र विनियोगः। ओम श्री सूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठ ऋषिः अनुष्टुप् छन्दः। श्री सूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ओम रथस्थं चिन्तयेद् भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पदमादिभिः अलङ्कृतम्। ओं विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रधनश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येषः स्तव इष्टः सदा मम श्री आरोग्यकरः चैव धनवृद्धे यशस्करः स्तव राजा इति ख्यातः त्रिषु लोकेषु विस्तृतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत् सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः भूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान्। नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे
विरंचि नारायण शंकरात्मने नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वित संभवात्मने सहस्रयोगोद भवभावभागिने सहस्रसंख्या युगधारिणे नमः यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं गूढमति प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुःसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विश्वसृजं प्रसिद्धं मुत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वगतस्य विष्णो रात्मा परमधाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते।
श्रीसूर्यस्तवराजस्तोत्र विनियोगः। ओम श्रीसूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः अनुष्टुप् छन्दः। श्रीसूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ओम रथस्थं चिन्तयेद् भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पदमादिभिः अलङ्कृतम्। ओं विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्ति हस्तो ब्रधनश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येषः स्तव इष्टः सदा मम श्री आरोग्यकरः चैव धनवृद्धे यशस्करः स्तव राजा इति ख्यातः त्रिषु लोकेषु विस्तृतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः भूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान्।